रामस्वमीननः यज्ञयुजो महेयश्च क्रतुः सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सूक्ष्मः सुघोषः सुहृदः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कुचलक्षणः नभस्किने विश्वस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतमः सोमा पुरुषोत्तमः विनयो जयः सत्यसन्धो दासार्हस्तात्पतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निरनन्तात्मा महो दर्शयोऽङ्गकः अजो महारः स्वाभाविकः